कुरु घण्टारमं तत्र देवता क्वाललाञ्छनम्। श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। आचम्य ॐ केशवाय स्वाहा, ॐ नारायणाय स्वाहा, ॐ माधवाय स्वाहा, ॐ गोविन्दाय नमः, ॐ विष्णवे नमः, ॐ मधुसूदनाय नमः, ॐ त्रिविक्रमाय नमः, ॐ वामनाय नमः, ॐ श्रीधराय नमः, ॐ हृषीकेशाय नमः, ॐ पद्मनाभाय नमः, ॐ दामोदराय नमः, ॐ सङ्कर्षणाय नमः, ॐ वासुदेवाय नमः, ॐ प्रद्युम्नाय नमः, ॐ अनिरुद्धाय नमः, ॐ वृषोत्तमाय नमः, ॐ मथोक्षजाय नमः, ॐ नारसिंहाय नमः, ॐ अच्युताय नमः, ॐ जनार्दनाय नमः, ॐ उपेन्द्राय नमः, ॐ हरये नमः, ॐ श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे प्राणानायम्य ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसमृतं ब्रह्म भूर्भुवस्सुवरोम् उपात्तदुरुदक्षेद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे तिरुमलतिरुपतिदेवस्थानसञ्चालित श्रीवेङ्कटेश्वरवेदविश्वविद्यालय प्राङ्गणान्तर्गत ध्यानारामे श्री उमाबृहदीश्वर देवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानं व्यावहारिकचान्दमानेन क्रोधिनाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे कृष्णपक्षे चतुर्दश्यां सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषण विशिष्टायां शुभतिथौ శ్రీపరమేశ్వరముద్దిశ్య శ్రీపరమేశ్వరప్రీత్యర్థం. ఇప్పుడు సంకల్పం అందరం కలిసి చెప్పుకుందాము. శ్రీ ఉమాబృహదీశ్వర శ్రీ ఉమాబృహదీశ్వర దేవతానుగ్రహేణ దేవతానుగ్రహేణ సర్వేషాం సర్వేషాం భక్తజనానాం సకలాపతో సకలాపతో నివృత్తిపూర్వక నివృత్తిపూర్వక సమస్తరోగ సమస్తరోగ ఉపశాంత్యర్థం ఉపశాంత్యర్థం చింతిత చింతిత మనోరథ మనోరథ సిద్ధ్యర్థం సిద్ధ్యర్థం క్షేమస్థైర్య క్షేమస్థైర్య ధైర్యవీర్య ధైర్యవీర్య విజయాభయ విజయాభయ ఆయురారోగ్య ఆయురారోగ్య ఐశ్వర్య ఐశ్వర్య అభివృద్ధ్యర్థం అభివృద్ధ్యర్థం ధర్మార్థ ధర్మార్థ కామమోక్ష కామమోక్ష చతుర్విధ చతుర్విధ పురుషార్థ సిద్ధ్యర్థం పురుషార్థ సిద్ధ్యర్థం ఆధ్యాత్మిక ఆధ్యాత్మిక ఆధిదైవిక ఆధిదైవిక ఆధిభౌతిక ఆధిభౌతిక తాపత్రయ తాపత్రయ నివృత్త్యర్థం నివృత్త్యర్థం ఆగామి ఆగామి సూచిత సూచిత సర్వారిష్ట సర్వారిష్ట నివృత్త్యర్థం నివృత్త్యర్థం సమస్త సమస్త ఘోర ఘోర ఉపశాంత్యర్థం ఉపశాంత్యర్థం సమస్త సమస్త దురిత దురిత ఉపశమనార్థం ఉపశమనార్థం సర్వేషాం సర్వేషాం భక్తజనానాం భక్తజనానాం సర్వారిష్ట సర్వారిష్ట పరిహారద్వారా పరిహారద్వారా సర్వాభీష్ట సర్వాభీష్ట సిద్ధ్యర్థం సిద్ధ్యర్థం తిరుమల తిరుపతి తిరుమల తిరుపతి దేవస్థానద్వారా దేవస్థానద్వారా సంకల్పితే సంకల్పితే మహాశివరాత్రి మహాశివరాత్రి అభిషేక అభిషేక దీక్ష దీక్ష మహోత్సవే మహోత్సవే శ్రీ ఉమాబృహదీశ్వర శ్రీ ఉమాబృహదీశ్వర దేవతాముద్దిశ్య దేవతాముద్దిశ్య శ్రీ ఉమాబృహదీశ్వర శ్రీ ఉమాబృహదీశ్వర దేవతాప్రీత్యర్థం దేవతాప్రీత్యర్థం ఆచార్యముఖేన ఆచార్యముఖేన లఘున్యాస లఘున్యాస పూర్వక పూర్వక. लिंगोद्भवकाल रुद्राभिषेचन षोडशोपचार पूजाविधानेन रुद्राभिषेक आख्यं कर्म करिष्ये। ओम अथातो रुद्रस्थानार्चनाभिषेक विधिं व्याख्यास्यामः। आत्मनि देवता स्थापयेतु। प्रजनने ब्रह्मातिष्ठतु। पादयोर्विष्णुस्तिष्ठतु। हस्तयोर्हरस्तिष्ठतु। बाह्वोरिन्द्रस्तिष्ठतु। जठरे अग्निस्तिष्ठतु। हृदये शिवस्तिष्ठतु। कंठे वसवस्तिष्ठन्तु। वक्त्रे सरस्वती तिष्ठतु। नासिकयोर्वायुस्तिष्ठतु। नयनयोश्चन्दारित्यौ तिष्ठेतां। कर्णयोरस्तिनो तिष्ठेतां। ललाटे रुद्रास्तिष्ठन्तु। मूर्ध्यादित्यास्तिष्ठन्तु। शिरसि महादेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। पृष्ठे पिनाकी तिष्ठतु। पुरतः शूली तिष्ठतु। पार्श्वयोः शिवाशङ्करो तिष्ठेतां। सर्वतो वायुस्तिष्ठतु। ततो बहिः अग्निर्ज्वालामालाः परिवृतस्तिष्ठतु। सर्वेष्वङ्गेषु सर्वा देवताः यथास्थानं तिष्ठन्तु। मां रक्षन्तु। अग्निर्मे वाचि स्थिरत इति यथा लिङ्गमङ्गानि संहृष्य। ॐ अग्निर्मे वाचि श्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा म आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः इति यथा लिङ्गमङ्गानि संहृष्य तदङ्गकलशाराधनं करिष्ये। कलशङ्गन्धपुष्पाक्षतैरभ्यर्च्य कलशस्य मुखे विष्णुः कण्ठे रुद्रस्तमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगुणास्पदाः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽख्यथर्वणः अङ्गैश्च सहिताः सर्वे कलश अम्बुसमाश्रिताः। ॐ आकलशे एषु धावति पवित्रे परिषिच्यते उक्थैर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वा भूतान्यापः प्राणा वा आपः पशव आपोन्नमापोऽमृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागुस्यापो ज्योतिगुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुवराप। ॐ गंगे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। उमा बृहदीश्वर पूजार्थं कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य ॐ सत्यो जातं प्रपद्यामि आसनं समर्पयामि। सत्यो जाताय वै नमो नमः। पाद्यं समर्पयामि। भवे भवे नाति भवे भवस्व माम्। हस्तयोः अर्घ्यं समर्पयामि। भवोद्भवाय नमः। आचमनीयं समर्पयामि। वामदेवाय नमः। अथ पञ्चामृतस्नानम्। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य संगथे क्षीरेण स्नपयामि। ॐ दधिक्रावण्णो अकार्षं जिष्णोरश्वस्य वाजिनः। सुरभिनो मुखाकरत्प्रणायुगुंषितारिषत्। दध्ना स्नपयामि। ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वः सवितोत्पुनः पवित्रेण वसोः सूर्यस्य रश्मिभिः। आज्येन स्नपयामि। ॐ मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुनक्तमुदोषसि मधुमत्पार्थिवगूरजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुं अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधुना स्नपयामि। ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय स्वामीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाभ्यः। शर्करया स्पयामि। ॐ याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगुंहसा। फलोदकेन स्नपयामि। ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उषधीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः। दोदकस्नानं समर्पयामि। अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप् परमपुरुषस्य एष देवता अग्निकृतचरमायामिष्टकायागुं सदरुद्रीये रुद्राभिषेके विनियोगः। सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः अनुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ परमेश्वर ऋषिः श्री उमाबृहदीश्वर विनियोगः। नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। मयो भवे च दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः। मयस्कराय च निरूढवसुबन्धात्मने अनामिकाभ्यां नमः। नमः शिवाय च ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः। शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषडु मयस्कराय च निरूढवसुबन्धात्मने कवचायुहं। नमः शिवाय च ज्योतिष्टोमात्मने नेत्रत्रयाय भूषडु शिवतराय च सर्वकृत्वात्मने अस्त्राय भटु भूर्भुवस्सोरोमितदिग्बन्ध। ध्यानम् आपाताळनभस्थलान्तभुमरब्रह्माण्डमा विस्फुरतु ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुमान्तामृतैः अस्तोका प्रथमेकमीशपरिसं वृत्तानुवाकाञ्जपन् ध्यायेदीप्सिप्रोभिषिञ्चेच्छिवं ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाश्चकलाश्चण्डकोदण्डहस्ताः प्रणतभयहराश्चाम्भवा मूर्तिभेदाः रुद्रास्त्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भर्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मार्दं च मे मृदं च मे यक्ष्मं च मे नामय दीर्घायुत्वं च मे मित्रं च मे भयं च मे च मे शयनं च मे सुषा च मे सुदिनं च मे। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो दैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदवे नमः। यात ईशः शिवतमा शिवं बभूव ते तनोः शिवा शरव्य या ते दृशतो भवकाशी तया नस्तनवासन्त यामिषं गिरियन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रदाङ्गुरुमाहि पुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा जगदयक्ष्मगो सुमना असद अध्यवोचत हि वक्ता प्रथमो दैव्योऽभिषग अहीरुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असूयस्ताम्रो अरुण उत बभ्रः सुमङ्गलः ये चेमागो रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाकुम्भेण ईमहे असौ यो सर्पतिरीरग्रीवो उदयनं गोपा अदृशन्नदृशन्नदहार्यः उदयनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रपञ्च धन्वनस्वनुभयोरार्त्र्योर्ज्याम् याश्च ते हस्त इषवः पराता भगवो वप अवदत्यधनुस्त्वनुं सहस्राक्षशते शुधे निशीर्य शय्याणां मुखा शिवो नः सुमना भव विज्यन्धनः कपर्दिनो विशल्यो बाणबाहुम् उत अनेशन्नस्येष व आभुरस्य निषङ्गथिः या ते हेतिर्मीढष्टमहस्ते बभूव ते धनुः तस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिजय धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यैषिस्तव नमो हिरण्याहवे नमो वृक्षेभ्यो केशेभ्यः पशूनां पतये नमः ससिंहाय त्विषीमते पशिनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां जगतां पतये नमो रुद्राय तत्ने क्षेत्राणां नमो नमः पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगडाभ्यस्त्रिगोहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशुभ्यो धन्वगृभ्यश्च वो नमो नमो मृगयुभ्यश्वरिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्तिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च दिविष्टाय च नमो मेढष्टमाय जेषुमदे च नमो। ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिधर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहरण्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णेषवे चायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः शिष्प्याय च फेन्याय च नमस्य गत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काक्याय च गह्वरेष्ठाय च नमो हृदय्याय च निवेष्प्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नम ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णषद्याय च नमोपकुलमानाय चाभिघ्नते च नम आख्यते च प्रख्यते च नमो वह्किरिकेभ्यो देवानागो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आनीवत्केभ्यः द्रापे अन्धदस्पदे दरिद्रन्नीललोहित येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मा रोमो येषाम् किञ्चन ममत् या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजीतया नो मृडजीवसे इमागो रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन् अनातुरम् मृडानो रुद्रोतनो मयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायजे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकम् मान उक्षन्तमुतमान उक्षितम् मानोऽवधीः पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उदपूरुषघ्ने क्षेत्रीराय सुम्नमस्मे ते अस्तु। रक्षा च नो अधिजदेव ब्रूह्यथा च नः शर्म यच्छद्विबर्हाः स्तुहि श्रुतम् गर्तसदयुवानम् मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः। परिणो रुद्रस्य हेतुर्वृणक्तु परिद्वेषस्य दुर्मतिरघायोः। अवस्थिरामघवद्भ्यस्तनश्वमेघ्वस्तोकायतनयाय मृडय मीढुष्टमशिवधमशिवो नः सुमना भव। परमे वृक्षायुधन्निधाय कृत्तिं वसानाचरपिनाकं बिभ्रदागहि विगिरदविलोहित नमस्ते अस्तु भगवः। यास्ते सहस्रगं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्नवेन्दरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगौ रुद्रा उपश्रिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् पथिरक्षयैलभृदाय व्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि। नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विष्मो यश्च नो द्वेष्टितं भोजम्भे दधामि। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। अग्नाविष्णु सजोषसे मा वर्धन्तु वाङ्गिरः। युग्मैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीरिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तं च माधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोजश्च मे सहश्च मायुश्च मे जरा च आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठ्यं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपदं च मे अर्धं च मे अर्धिश्च मे क्लृप्तं च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे रयश्च मे अर्हतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊरुश्च मे सुहृदा च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मा औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णधरं च मे क्षितिश्च मे कूयवाश्च मेऽन्नं च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे। अश्वाच मे मृत्तिकाच मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे सीसं च मे त्रिपुश्च मे श्यामं च मे लोहं च मे अग्निश्च महापश्च मे वीरुधश्च म ओषधयश्च मे कृष्णपश्यं च मे कृष्णपश्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे तेजश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च म उपागुंसुश्च मे यामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे दिग्राज्ञाश्च मे इन्द्राज्ञश्च मे वैश्वदेवश्च मे त्वदीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्रीवतश्च मे हारियोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सुखश्च मे च चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे रजवने च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च म आधवनीयश्च महाग्नीध्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पटदाश्च मे वभृतश्च मे स्वाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे जतिश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृत्व मे साम च मे स्तोमश्च मे युश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियै च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्यवाच्च मे दुर्यौही च मे पष्ठवाच्च मे पष्ठौही च म उक्षा च मे वशा च म रभश्च मे वेहश्च मे अड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् पानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् दुःश्रोत्रै यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्चाभिजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्टयश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुत्थामदानि शकुंसि षद्विश्वे देवाः सूक्तवाचः पृथिवीमाकर्मामाहिंसेर्मधुमरिष्ये मधुजरिष्ये मधुवक्ष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्तिः शान्तिः शान्तिः। जातवेदसे पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वरूपा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एव सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्व उदैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीराज्यम् ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिः समिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषं पशुम् तं यज्ञम् बर्हिषि प्रौक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् बृहदाज्यम् पशोस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः रजस्सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यदधुः कविधाव्यकल्पयन् मुखम् किमस्य कौ बाहू कावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्य आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत पद्भ्याम् भूमिर्दिशः श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदर्यास्ते धाता पुरस्ताद्यमुदाजहार शक्रः प्रविद्वान् प्रतिनश्चरस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः। अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तदाधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्यातपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचम् ब्राह्मम् जनयन्तः देवाग्रे तदब्रुवन् यस्मैवम् ब्राह्मणो विद्यात् तस्य देवा असनुवशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण तच्छय्योरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जयातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः। तामग्निवर्णान् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु दुष्टाम् दुर्गाम् देवीगुं शरणमहम् प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरधि दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यविदातनूनाम् पृतराजितगुंसहमानमुग्रमग्नियोः परमात् सधस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अधिदुरितात्यग्निः। प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्जाग्ने धनवम् विप्रयस्वास्मभ्यम् च सौभगमाययस्व गोभिर्जुष्टमयजो निषिक्तम् दवेन्द्र विष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीम् लोक इह मादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। सहनावतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ वामदेवाय नमः। स्नानं समर्पयामि। स्नानानन्तरम् आचमनीयं समर्पयामि। ज्येष्ठाय नमः। वस्त्रं समर्पयामि। श्रेष्ठाय नमः। उपवीतं समर्पयामि। रुद्राय नमः। आभरणानि समर्पयामि। कालाय नमः। गन्धं समर्पयामि। कलविकरणाय नमः। अक्षताः समर्पयामि। बलविकरणाय नमः। बिल्वदलं समर्पयामि। ॐ भवाय देवाय नमः। ॐ सर्वाय देवाय नमः। ॐ ईशानाय देवाय नमः। ॐ पशुपतये देवाय नमः। ॐ रुद्राय देवाय नमः। ॐ उग्राय देवाय नमः। ॐ भीमाय देवाय नमः। ॐ महते देवाय नमः। ॐ भवस्य देवस्य पत्न्यै नमः। ॐ सर्वस्य देवस्य पत्न्यै नमः। ॐ ईशानस्य देवस्य पत्न्यै नमः। ॐ पशुपतेर्देवस्य पत्न्यै नमः। ॐ रुद्रस्य देवस्य पत्न्यै नमः। ॐ उग्रस्य देवस्य पत्न्यै नमः। ॐ भीमस्य देवस्य पत्न्यै नमः। ॐ महतो देवस्य पत्न्यै नमः। ॐ निधनपतये नमः। ॐ निधनपदान्तिकाय नमः। ॐ ऊर्ध्वाय नमः। ॐ ऊर्ध्वलिङ्गाय नमः। ॐ हिरण्याय नमः। ॐ हिरण्यलिङ्गाय नमः। ॐ सुवर्णाय नमः। ॐ सुवर्णलिङ्गाय नमः। ॐ दिव्याय नमः। ॐ दिव्यलिङ्गाय नमः। ॐ भवाय नमः। ॐ भवलिङ्गाय नमः। ॐ शर्वाय नमः। ॐ शर्वलिङ्गाय नमः। ॐ शिवाय नमः। ॐ शिवलिङ्गाय नमः। ॐ ज्वलाय नमः। ॐ ज्वललिङ्गाय नमः। ॐ आत्माय नमः। ॐ आत्मलिङ्गाय नमः। ॐ परमाय नमः। ॐ परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गं स्थापयति पाणिमन्त्रं पवित्रम्। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कमर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणिने नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिपिविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ शर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ सितिकण्ठाय नमः। ॐ शिवाप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामारये नमः। ॐ मन्थकासुरसूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधये नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ मृगपाणये नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्काय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ सुरमयाय नमः। ॐ त्रयीमूर्तये नमः। ॐ मनीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ हविषे नमः। ॐ यज्ञमयाय नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धर्षाय नमः। ॐ गिरीशाय नमः। ॐ गिरीशाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्वने नमः। ॐ गिरिप्रियाय नमः। ॐ कृत्तिवाससे नमः। ॐ पुरारातये नमः। ॐ भगवते नमः। ॐ तमसाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपतये नमः। ॐ स्थाणवे नमः। ॐ महिर्बुद्ध्याय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपरशवे नमः। ॐ अजाय नमः। ॐ पाशविमोचकाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ हरये नमः। ॐ पोषदन्तभिदे नमः। ॐ अव्यग्राय नमः। ॐ दक्षाध्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रभिदे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ श्रीपरमेश्वराय नमः। ॐ श्री उमाबृहदीश्वरस्वामिने नमः। नानाविधपरिमళपत्रपुष्पाक्षतान् समर्पयामि। धूपः बलाय नमः। धूपमाघ्रापयामि। बलप्रमथनाय नमः। दीपं दर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि। सर्वभूतदमनाय नमः। नैवेद्यं श्री उमाबृहदीश्वरस्वामिने नमः। नारिकेलसकलसहित अमृतफलान् निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृताभिधानमसि। उत्तरापोषणं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। आचमनीयं समर्पयामि। मनोन्मनाय नमः। ताम्बूलं समर्पयामि। ॐ अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। श्रीउमाबृहदीश्वरस्वामिने नमः। कर्पूरनीराजनं दर्शयामि। नीराजनानन्तरम् आचमनीयं समर्पयामि। नमस्करोमि। नमः पार्वतीपतये। हर हर महादेव। ॐ सत्यो जातं प्रपद्यामि। सद्यो जाताय वै नमो नमः। भवे भवे नातिभवे भवस्व मां। भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो। गौरीमिमाय सलिला नितक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन्। कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गिः प्रचोदयात्। श्री उमामृहदीश्वरस्वामिने नमः। मन्त्रपुष्पं समर्पयामि। ॐ ईशानः सर्वविद्यानामीश्वरः ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। आत्मप्रदक्षिणनमस्कारान् समर्पयामि। छत्रमाच्छादयामि। चामराभ्यां वीजयामि। नृत्यं दर्शयामि। गीतं श्रावयामि। दर्पणं दर्शयामि। आन्दोलिकमारोहयामि। समस्तराजोपचार भक्त्युपचार शक्त्युपचार पूजाः समर्पयामि। यस्य स्मृत्या च रामोक्त्यतमः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सज्जो वन्दे तमीश्वरं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वर यत्पूजनं मया देव परिपूर्णं तदस्तु ते। अनेन अकुन्यासपूर्वकरुद्राभिषेचनेन भगवान् सर्वात्मकः श्री उमाबृहदीश्वरः सुप्रीणातु। ఏతత్ఫలం పరమేశ్వరార్పణమస్తు. ఇప్పుడు అందరూ కూడా క్షమాప్రార్థన చెప్పండి. కరచరణకృతం వా కరచరణకృతం వా కర్మవాక్కాయజం వా కర్మవాక్కాయజం వా శ్రవణనయనజం వా శ్రవణనయనజం వా మానసం వా పరాధం మానసం వా పరాధం విహితమవిహితం వా విహితమవిహితం వా సర్వమేతక్షమస్వ సర్వమేతక్షమస్వ. జయ జయ కరుణాబ్ధే జయ జయ కరుణాబ్ధే శ్రీ మహాదేవ శంభో శ్రీ మహాదేవ శంభో. సూర్యచంద్రాగ్నినేత్రాయ నమః కైలాసవాసినే అంబికా ప్రాణనాథాయ మహాదేవాయ మంగళం. శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం. Oh.